तेषां त्रयन्तां सुरुग्रहम् उप्रयामास योगीन्द्रां तं वन्दे यमुनावयम्। नमो यमुनाय यमुनाय नमो नमः। यमुनाय यमुनाय नमो नमः। नमो यमुनपदाचार्य विकारितात्मने विदिताखिल वेद्याय गुरवे विदितात्मने। नमो चिन्ताद्भुता क्लिष्टा ज्ञानवैराग्यरासये नाथाय मुनये गादा भगवद्भक्ति सिन्धवे। तस्मै नमो मधुजिताङ्घ्रिसरोजतात्वा ज्ञानानुरागमयिमातिशयान्तसिंहे नाथाय नाथ मुनये त्रपरात्र चापि नित्यं यदीयचरणौ शरणं मदीयम्। भूयो नमो परिमिताच्युतभक्तितत्त्वा ज्ञानामृताब्धिपरिवाहसुवीर्वचोभिः लोकेवतीर्ण परमार्थ समग्र भक्ति योगाय नाथ मुनये यमिनम्बराय। भक्तेन याश्चिदचिदित्वरतात्स्वभाव भोगापवर्गतदुपाय गतिरुदारः सौन्दर्शयन् निरमिमीत पुराणरत्नं तस्मै नमो मुनिवराय पराशराय। माता पिता युवतयस्तनया विभूतिः सर्वं यदेव नियमेन मदन्वयानाम् आद्याशनाकुलपतेर्वकुलाभिरामं श्रीमातदाङ्घ्रियुगलं प्रणमामि मूर्धा। जनमुरनिमे श्रुतिशिरासु च भाति अस्मिन् अस्मन्मनोरथपदः सकलः समेति स्वामिनां कुलधनं कुलदैवतं तात पादारविन्दमरविन्दविलोचनस्य। भक्तेन यस्य महिमाणवशीकराणुः शक्यो न मातुमपि सर्वपितामहाद्यैः कर्तुं तदीयमहिमा स्तुतिमुद्यताय मह्यं नमस्तु कवये निरपात्रपाय। यदवाश्रमावधियथामतिवाप्यसक्तः स्तौमेवमेव खलु तेऽपि सदा स्तुवन्तः वेदाः चतुर्मुखमुखाः समाहारवन्तः उमाजतोरणकुलाचलयोर्विशेषः। किं सशक्यतिशयेन नु तेऽनुकम्प्यः स्तोतापितु स्तुतिकृतेन परिश्रमेण अत्र समस्तसुलभो मम मन्दबुद्धे मृत्युद्यमो यमचितो मम चाब्जनेत्र। नावेक्षसे यदि ततो भुवनान्यमुनि नालं प्रभो भवितुमेव कुतः प्रवृत्तिः एवं निसर्गसुहृदि त्वयि सर्वदन्तो स्वामिन्न चित्रमिदमाश्रितवात्सलत्वम्। स्वाभाविकानवधिकातिशये श्रीश्रितं नारायण त्वयि नमृष्यति वैदिकाका ब्रह्मा शिवा सतमख परमास्वराणि वेदेऽपि यस्य महिमाणवविभृशस्ते। श्रीः श्रियः परमसत्तसमाश्रया कः कः पुण्डरीकनयनः पुरुषोत्तमकः अस्यायुतायुतशतैककणां सकांसे विश्वं विचित्रचिदचिप्रविभागवृत्तम्। वेदापहार गुरुपातकदैत्यपीडा द्यापद्विमोचनमहिष्ठफलप्रदानै पुण्या प्रजा पशुपति परिपातिकस्य तदोदकेन स
शिवा स्वशिरोधृतेन कस्योदरे हरविरिञ्चि मुखः प्रपञ्चः कुरक्षति मम जनिष्ठ च कस्य नावे निगीर्य पुनरुद्विरति स्वधन्या वाक्येन चैष परवानिति सव्यशङ्का शीलरूपचरितैः परमा प्रकृष्ट सत्त्वेन सात्विकतया प्रबलैः शास्त्रैः तदैव परमार्थमिदं मतैस्ता नैवासुरा प्रकृतया प्रभवन्ति बोद्धुम् उल्लङ्घिता त्रिविधसीमसमतिशायि सम्भावनं तव परिभ्रमिमा स्वभावम् मायाबलेन भवतापि निगुह्यमानं पश्यन्ति केचिदनिशं त्वदनन्यभावा यदण्डमण्डान्तरगोचरं च यद् दशोत्तराण्यवर्णानि यानि च गुणप्रधानं पुरुषः परं पदं परात्परं ब्रह्म च ते विभूतया वशीवदन्यो गुणवान् ऋजुःशुचिः मृदुर्दयालुर्मधुरस्थिरसमः कृताज्ञस्तमसि स्वभावता समस्तकल्याणगुणामृतोदधि उपार्युपार्याब्जभुवोऽपि पुरुषान् प्रकल्प्यते शतमेध्यनोक्रमान् निरास्पदेकैकगुणावदीप्सया सदा स्थितानो जमतोऽतिसेरते तदाश्रितानां जगदुद्भवस्थिति प्रणश संसार विमोचनादयः भवन्ति लीलाभिदया सवैदिका त्वदीय गम्भीरमनोनुसारिणा नमो नमो वाङ्मनसाति भूमये नमो नमो वाङ्मनसैकभूमये नमो नमो नन्दमहाविभूतये नमो नमो नन्ददैकसिन्धवे न धर्मनिष्ठोऽस्मि न चात्मवेदी न भक्तिमस्तः शरणारविन्दे अकिञ्चनो नान्यगति शरण्या त्वत्पादमूलं शरणं प्रपदे न निन्दितं कर्म तदस्ति लोके सहस्रशोऽयन्न मया व्यदायि सोऽहं विभागावसरे मुकुन्द गृह्णामि सम्प्राप्य गतिस्तवाग्रे निमज्जतोऽनन्तभवार्णवान्तः चिराय मे कुलमिव शिलाब्धा त्वयामिलाप्तं भगवन्निधानीम् अनुत्तमं पात्रमिदं दयाया अभूतपूर्वं मम भावि किं वा सर्वं सहे मे सहजं हि दुःखम् किन्तु त्वदाग्रे शरणागतानां पराभवो नातनते विरूपः निरासकस्यापि न तावदुःसहे महे सहातुं तव पादपङ्कजम् वृथा निरास्तोऽपि शिशुस्तनन्दयो न जातु मातु शरणो धिया सति तवामृतस्यन्दिनि पादपङ्कजे निवेशितात्मा कथमन्यदिच्छति नितेरविन्दे मकरन्दनिर्भरे मधुव्रतो नेचुरकं विवियते त्वदङ्घ्रिमुद्दिश्य कदापि केनचित् यथा तथा वापि सकृत्कृतोऽञ्जलिः तत्रैव मुष्णप्रसुवान्यसे सता सुवानि पुष्णाति न जातु हीयते उदीर्णसंसारतवासु सूक्ष्मम्
क्षणेन निर्वाप्य परां च निर्वृतिम् प्रयासति त्वच्चरणामृताम्बुजा द्वयानुरागामृतसिन्धुशेखरा विलासविक्रान्तपरावरालयम् नमस्यतार्ति क्षपणे कृताक्षणम् दानं मदीयं तव पादपङ्कजं कदा नु साक्षात्करवाणि चक्षुषा कदा पुनः शङ्करथङ्गकल्पक ध्वजारविन्दाङ्कुशवज्रलाञ्छनम् त्रिविक्रमाद्वाचरणामृतद्वयं मदीयमूर्धन्मबलं करिष्यति विराजमानोज्ज्वलपीतवाशसं स्मितातशिशूनसममलच्छविम् निमग्ननाभिं तनुमध्यमुल्लसा विशालवक्षस्थलशो विलक्षणम् सकाशतं जकिणकर्कशैः चतुर्विराजानुविलम्बिभिर्भुजैः प्रियावतं सोत्पलकर्णभूषणा श्लथालकाबन्धविमर्दसंशिवी उदग्रपीनं सविलम्बिकुण्डला लकावलीबन्धुरकम्बुकन्धरम् मुखाश्रियान्यकृतपूर्णनिर्मला मृतां सुबिम्बं गुरुज्ज्वलश्रिया मुग्धमुग्धाम्बुजचारुलोचनं सबरीभ्रमाभ्रुल्लतमुज्ज्वलाधरम् सुचिस्मितं कोमलगण्डमण्डसां ललाटपर्यन्तविलम्बितालकम् किरीटाङ्गदहारकण्ठिका मणीन्द्रकाञ्चीगुणनुपुरादिभिः गदाधनुर्वरे लसतुलस्य वनमालयोज्ज्वलम् सकर्तयस्य भवनं भुजान्तरं तव प्रियं धाम यदीयजन्मभूः जगत्समस्तं यदपाङ्गसंश्रयं यदर्थमम्भोधिरमन्त्रबन्धिता स्वरूप्येण सदानुभूतया चतुर्ववरभीष्मयमददानया गुणेन रूपेण विलासचेष्टितैः सदा तवैवोचितया तव श्रिया तया सहासीनमनन्तभोगिनी प्रकृष्टविज्ञानबलैकधामनि मणिव्रातमयूखमण्डला प्रकाशमानोदरदीर्घनामनि निवासशय्यासनपादुकांशुको प्रधानवर्षतपवारणादिभिः शरीरभेदैस्तव शेषतां गतैः यथोचितं शेष इति ऋते जनैः दासः सखा वाहनमासनं ध्वजो यस्ते पितानं व्यजनं त्रयीमयः उपास्थितं तेन पुरोगरोत्मता तदङ्घ्रिसंवर्धकिरं प्रशोभिना त्वदीयभुक्तोज्जितशेषभोजिना त्वया दृशिष्टात्मभरेण यदि यथा प्रियेण सेनापतिनान्यवेदिता तथानुदानं तमुदारवीक्षणैः हताखिलक्लेशमलैः स्वभावतः तदानुकूल्यैकरसैस्तवोचितैः परिचारसाधनैः निषेव्यमाणं सचिवैर्यथोचितम् अपूर्वनानरसभावनिर्भर प्रबुद्धया मुग्धविदग्धलीलया क्षणानुवच्छेत्तपराधिकालया प्रहर्षयन्तं महिषीं महाभुजम् अचिन्तदिव्य
अत्यद्भुतनित्ययौवन स्वभावलावण्यमयामृतोदरिम् श्रियं भक्तजनैकजीवितं समर्थमापत्सकमर्थिकल्पकम् भवन्तमेवानुचरन् निरन्तरं प्रशान्तनिःशेषमनोरथान्तरः वदाहमैकान्तिकनित्यकिङ्करा प्राणशयिष्यामि सनाथजीवितः दिव्यशुचिमविनीतं निर्दयं मामलज्जं परमपुरुषयोऽहं योगिवर्याग्रगण्यैः विधिशिवसनकादेर्जातुमभ्यन्तदूरं तव परिजनभावं कामये कामवृत्ता अपराधसहस्रभाजनं पतितं भीम भवार्णवोदरे भगतिं शरणागतं हरे कृपया केवलमात्मसात् कुरु विवेकघनान्दधिं मुखे बहुधा सन्ततदुःखवर्षिणी भगवान् भवदुर्दिने पथा स्खलितं मामवलोकयाच्युता सा परमार्थमेव मे शृणु विज्ञापनमेकमग्रतः यदि मे न दयिष्यसे ततो दयनीयस्तव नाथ दुर्लभः अहं तदृतेन नाथवान् मदृते त्वं दयनीयवान् च इति निर्मितमेतदन्वयं भगवन् पालय मास्मजिह्वः पुरादिषु योऽपि कोऽपि वा गुणदोषानि यथा तथा विदा तदहं तव पादपद्मयो रहमद्यैव मया समर्पितः नाथ यदस्ति योऽस्म्यहं सकलं तद्धि तवैव माधव नियतः सन्ति प्रबुद्धधीरथवा किं नु समर्पयामि ते अवबोधितवानिमां यथा मयि नित्यं भवदीयतां स्वयं विभयैवमनन्यभोग्यतां भगवान् किमपि प्रयच्छ मे भवदास्य सुखैकसङ्गिनां भवने स्वस्तपि कीटजन्म मे इतरा वसथेषु मास्मभूत् अपि मे जन्म चतुर्मुखात्मना कृतदाकारविलोकजशय तृणीकृतानोत्तममुक्तिमुक्तिभिः महात्मनिर्मामवलोक्यतां नया क्षणेऽपि ते यद्विरहोति दुःसहः देहं न प्राणान्न च सुखमशेषाविलसितं न चात्मानं नान्यत् किमपि तव शेषात्वविभवात् बहिर्भूतं नाथ क्षणमपि स एयातु सतदा विनाशं तत्सत्यं मधुमथनविज्ञापनमिदम् दुरन्तस्य नादेरपरिहरणीयस्य महतो हीनचारोऽहं नृपसुरसुभस्यास्पदमपि दया सिन्धो बन्धो निरवधिकवात्सल्यजलदे तव स्मारं स्मारं गुणगणमिति गतवे अनिच्छन्नप्येवं यदि पुनरितेच्छन्निवरजा अमच्छन्नच्छदमस्तुतिवचनभङ्गीमरचयम् तथापीत्थं रूपं वचनमवलम्ब्यापि कृपया त्वमेवैवं भूतं धरणिधर मे शिक्षय मना त्वं माता त्वं दैततनयास्तं प्रियसुरी त्वमेव त्वं मित्रं गुरुरपि गतिश्चासि जगताम् त्वदीयस्तत्प्रीत्यास्तव परिजनस्तद्गतिरहं
प्रपन्नश्चैवं सत्यहमपि तवैवास्मि हरा जानीपाहं वंशे महति जगति ख्यातयशसं सुचीनं युक्तानां गुणपुरुषतत्त्वस्थितिविदाम् निसर्गा देवता चरणकमलैकान्तमनसाम् अधोदः पापात्मा शरणद निमज्जामि तमसि मर्यादाशूद्रा चलमशिरसूया प्रसवपो कृतघ्नो दुर्माणि स्मर परवशो वञ्चन परा विशंसा पापिष्ठः कथमहमितो दुःखजलदे कृपारादुत्तीर्णास्तव परिचरेयं चरणयो रघुवर यदभुस्तं तादृशो वायसस्य प्रणत इति दयालुर्यस्य चैद्यस्य कृष्ण प्रतिभवमपराधोर्मुग्धसायुज्यदोः वद किम पदमागास्तस्य ते श्रीक्षमाया मनो प्रपन्नस्य कृतेव नाथ तवाहमस्मीति च याचमानः भवानुकम्प्यः स्मरतः प्रतीकां मदेकवरजं किमिदं व्रतन्ते अकृत्रिमत्वच्चरणारविन्द प्रेम प्रकर्षावधिमात्मवन्तम् पितामहं नाथ मुनिं विलोक्य प्रसिद्धमद्वृत्तमचिन्तयित्वा अकृत्रिमत्वच्चरणारविन्द प्रेम प्रकर्षावधिमात्मवन्तम् पितामहं नाथ मुनिं विलोक्य प्रसिद्धमद्वृत्तमचिन्तयित्वा पदामोरुआध्याना विध्वस्ताशेषकल्मष वस्तुतामुपयातोऽहं यामुनेयं नमामि तं पदामोरुआध्याना विध्वस्ताशेषकल्मष वस्तुतामुपयातोऽहं यामुनेयं नमामि तं जस्कपदाब्जरणेये चुते चापहरुषवम् नमो नमः श्रीमते रामानुजाय नमः। जयति राजं अजयति राजं भववीरो भजयति राजं भजयति राजं भजयति राजं भववीरो भजयति राजं भजयति राजं अजयति राजं भववीरो भजयति राजं भजयति राजं भजयति राजं भववीरो यतिपदि पद जलकणिका शेख चक्षुरपदायुग्म विवेक यस्य तु साला जलयोर्लोक तस्य पदेन हतोऽयमलोक भजयति राजं भजयति राजं भजयति राजं भववीरो भजयति राजं भजयति राजं भजयति राजं भववीरो चिन्तय सर्वं चिदतिरूपं तनुरितियास्य हरेरनुरूपं तस्मात् कस्मिन् कलयसि कोपं पश्चात् भजसि दुरपं तापं भजयति राजं भजयति राजं भजयति राजं भववीरो भजयति राजं भजयति राजं भजयति राजं भववीरो यच्चूरामन्तरहास्यं वेदतां
चरणाद्वयदास्यमुपास्यं तं विपरीतं मतमपहास्यं भजयति राजं भजयति राजं भजयति राजं भववीरो भजयति राजं भजयति राजं भजयति राजं भववीरो वैष्णवकुलगुणभूषणचिन्तां मातुर् निजकुलशीलाहन्तं यतिपतिरेव हि गुरुरेतेषा इति जानीहि महत्त्वं तेषां भजयति राजं भजयति राजं भजयति राजं भववीरो भजयति राजं भजयति राजं भजयति राजं भववीरो विद्यनिपुणोपयमिचन्ये तेजाधनिनो भयमिचन्ये तदकुलजात भयमिचन्ये ते सुकलिं परिपूर्णं मन्ये भजयति राजं भजयति राजं भजयति राजं भववीरो भजयति राजं भजयति राजं भजयति राजं भववीरो यमकिङ्करकरमूले शूले पददवियातिः फाले फाले दहति तनुं प्रतिकूले काले सम्भ्रमयसि तत्काले बाले भजयति राजं भजयति राजं भजयति राजं भववीरो भजयति राजं भजयति राजं भजयति राजं भववीरो सुमसुमुखारं शोभितमारं प्रतिसुखसारं युवति शरीरं गजजीवितामतिघोरविकारं दृष्ट्वा गच्छसि दूरं दूरं भजयति राजं भजयति राजं भजयति राजं भववीरो भजयति राजं भजयति राजं भजयति राजं भववीरो नरवाहन गजतुरगारूढ नारीसुतपोषण गुणमूढ नानारञ्जकविद्या प्रौढ नागरिका किं यतयो मूढा भजयति राजं भजयति राजं भजयति राजं भववीरो भजयति राजं भजयति राजं भजयति राजं भववीरो यस्य मुखासायति पतिसूक्ति पाच्यकरासा विलसति मूर्ति नरके पतितं नव नवयोक्ति महिरक्षति सामान्यनिरोधे भजयति राजं भजयति राजं भजयति राजं भववीरो भजयति राजं भजयति राजं भजयति राजं भववीरो श्रुतिशिरसामाद्यन्तभिदोष स्तोत्रानभिमतमति वैदोष प्रथमं मङ्गलमश्रितविशेषं फलपदितिं प्रकृतकृतभाषं भजयति राजं भजयति राजं भजयति राजं भववीरो भजयति राजं भजयति राजं भजयति राजं भववीरो तस्करधारभिदूषकधूर्त तस्करमौनिदिगम्बरभेद नूतनीकृतधनमदमास
मुखाधिकारं भजयति राधं भजयति राधं भजयति राधं भववीरो भजयति राजं भजयति राजं भजयति राधं भववीरो लोकासायम्बरकवचितगात्रं कलिकलमण्डलबन्धपभेद विकृतशिखा हरिणा निजसूतं राक्षससैतायन सुरभूतं भजयति राजं भजयति राधं भजयति राधं भववीरो भजयति राधं भजयति राधं भजयति राधं भववीरो यमुनमपूर्णत्रिभोज्ज्वलगात्रं रामाजाक्षमुनिकणपात्रं कोमलसटरिपुपदयुगमात्रं श्रीमाधवसेनापतिमेतं भजयति राधं भजयति राधं भजयति राधं भववीरो भजयति राधं भजयति राधं भजयति राधं भववीरो काले गामे परमहितार्थं तेनास्थापि गुरो पदतीर्थं तरकुलदैवतहितपुरुषार्थं सकलोपायाधिकचरमार्गं भजयति राधं भजयति राधं भजयति राधं भववीरो भजयति राधं भजयति राधं भजयति राधं भववीरो प्रवचन सक्ता प्राज्ञायुक्त परहित सक्ता परमविराट नानादैवतभाष्यायुक्तो स्वभावति मुक्तो भवति न मुक्ता भजयति राधं भजयति राधं भजयति राधं भववीरो भजयति राधं भजयति राधं भजयति राधं भववीरो सञ्चय सकलमुपायाचरणं जय रामानुजचरणौ शरणं पश्यसि तमसा पारं नित्यं साचं साचं पुनरपि साचं भजयति राधं भजयति राधं भजयति राधं भववीरो भजयति राधं भजयति राधं भजयति राधं भववीरो भगवत रामानुजसत्रिंश पालग्राम गुरुतमभञ्च कौरिण्यकविराः पवित्र रङ्गार्यो यति राजा स्तोत्रं भजयति राजं भजयति राधं भजयति राधं भववीरो भजयति राजं भजयति राधं भजयति राधं भववीरो भजयति राजं भजयति राधं भजयति राधं भववीरो भजयति राजं भववीरो भजयति राजं भववीरो यत्र प्रपन्न भगवान को होला सररारा वैकुण्ठधामैना योगतो काजानि होला सरराहनि वैकुण्ठधामैना योगाडो कादारे होला सररारा वैकुण्ठधामैना कीर्तनमा जाऊँ हामी सत्सङ्गमा जाऊँ कीर्तनमा जाऊ हामी सत्सङ्गमा जाऊ साथी सङ्गी सबै मिली हरि भजन गाऊँ साथी सङ्गी सबै मिली हरि भजन गाऊ यो बाटो कहाँ जाने होला सरराहनि वैकुण्ठधामैना यो बाटो कादारे होला सररारा
तिरमिरेमा जपा संध्या गर्ने बिहानको तिरमिरेमा जप सन्ध्या गर्ने भगवानको भजन गरे भव सागर तरने भगवानको भजन गरे भव सागर तार्ने भगवानको भजन गरे भव सागर तरने भगवानको भजन गरे भव सागर तार्ने यो बाटो कहाँ जाने होला सरर हामी वैकुण्ठ धाममा। यो बाटो मानवको चोला हाम्रो राम्रो काम गर्ने मानवको चोला हाम्रो राम्रो काम गर्ने मानवको अजम्बरी छैनन् कोही एक दिन मर्ने अजम्बरी अजम्बरी छैनन् कोही एक दिन मर्ने अजम्बरी छैनन् कोही यो बाटो कहाँ जाने होला सरर हामी वैकुण्ठ धाममा। यो बाटो यो बाटो कहाँ जाने होला सरर हामी वैकुण्ठ धाममा। यो बाटो रिसरग अहङ्कार गर्नु आखिर किन रिसरग रिसरग अहङ्कार गर्नु आखिर किन रिसरग आज भन्दै भोलि भन्दै अंश जाने दिन आज भन्दै आज भन्दै भोलि भन्दै अंश जाने दिन आज भन्दै भोलि भन्दै आउँछ जाने दिन यो बाटो कहाँ जाने होला सरर हामी वैकुण्ठ धाममा। यो बाटो कुनै हरि सृष्टिकर्ता दयाका हुन् खानी कुनै हरि सृष्टिकर्ता दयाका हुन् खानी हरितिरै ध्यान लगाऊ झुट्टा संसार जाने हरितिरै हरितिरै ध्यान लगाऊ झुट्टा संसार जाने हरितिरै यो बाटो कहाँ जाने होला सरर हामी वैकुण्ठ धाममा। यो बाटो सत्कर्ममा लागिरहे सबको भलो होला सत्कर्ममा सत्कर्ममा लागिरहे सबको भलो होला सत्कर्ममा फेरि पाउन कठिन छ है मानिसको झोला फेरि पाउन फेरि पाउन कठिन छ है मानिसको झोला फेरि पाउन कठिन छ है मानिसको झोला। यो बाटो कहाँ जाने होला सरर हामी वैकुण्ठ धाममा। यो बाटो सररा हामी वैकुण्ठ धाममा सररा हामी वैकुण्ठ धाममा।
बैकुंठनाथ भगवान को। ला यही भजन का